एकदन्ताय नमः गुल्भ पूजयामि। विघ्नराजाय नमः जानुने पूजयामि। अकुवाहनाय नमः उरुं पूजयामि। हेरम्बाय नमः गटिं पूजयामि। कौमार्यै नमः ॐ नाभिं पूजयामि। लम्बोदराय नमः उदरं पूजयामि। गौरीसुताय नमः स्तनौ पूजयामि। गणनाथाय नमः नाभिं पूजयामि। पाशास्ताय नमः हस्तौ पूजयामि। गणेशाय नमः हृदयं पूजयामि। शूलकण्ठाय नमः कण्ठं पूजयामि। स्कन्दाग्रजाय नमः स्कन्दौ पूजयामि। गजवक्त्राय नमः वक्त्रं पूजयामि। विघ्नहन्त्रे नमः नेत्रौ पूजयामि। शूर्पकर्णाय नमः कर्णौ पूजयामि। बालचन्द्राय नमः ललाटं पूजयामि। सर्वेश्वराय नमः शिरः पूजयामि। महागणाधिपतिदेवतायै नमो नमः। सर्वाण्यङ्गानि पूजयामि। अष्टोत्तरशतनाम पूजाख्यं कर्म करिष्ये। ॐ विनायकाय नमः। ॐ विघ्नराजाय नमः। ॐ गौरीपुत्राय नमः। ॐ गणेश्वराय नमः। ॐ स्कन्दाग्रजाय नमः।